सरोज वदना वदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिं क्रियात् सकल सुजन स्वजनान् सज्जनान् सुरभारती समर्चकान् संस्कृत साप्ताहिकी श्रोतृवृन्दकान् नमस्कुर्वाणा इयमहं निधि झाः। अयि ज्ञान वयो वृद्धाः सुधियः श्रोतारः हार्दिकं स्वागतम् अभिनन्दनं च भवतां समेषाम् आकाशवाण्याः श्रव्य संस्कृत पत्रिकायाः संस्कृत साप्ताहिक्याः नूतने अस्मिन् मनोविनोदकरे अङ्के। कथ्यते यत् संस्कृत साहित्ये सुभाषितानामस्ति विशिष्टो महिमा। पृथिव्यां त्रीणि रत्नानि जलमन्नं सुभाषितम् इति तु श्रुतमेव अस्माभिः। सुभाषितानि लोकस्य गतिं मतिं स्थितिं च परिवर्तयितुं क्षमानि सन्ति। अद्य एतादृशमेव सुभाषितरत्नमेकमादाय उपस्थितः अस्ति अस्मदीय सहयोगी डॉक्टर रूपलाल शर्मा। कलहान्तानि हर्म्याणि कुवाक्यानां च सौहृदम् कुराजान्तानि राष्ट्राणि कुकर्मान्तं यशो नृणाम्। अर्थात झगड़ों से परिवार टूट जाते हैं, गलत शब्द के प्रयोग करने से दोस्ती नष्ट हो जाती है, बुरे शासकों के कारण राष्ट्र का विनाश होता है तथा बुरे कर्म करने से यश भी नष्ट हो जाता है। अयि भगवद्रस रसिक प्राणभूताः अधुना च कार्यक्रम स्वभावानुगुणं कालोऽस्ति प्रसंग प्रभागस्य। प्रभागे अस्मिन् भावपूर्णं हरिशरणाष्टकं शृण्मः। तदिदं सुमधुर स्वरेण प्रस्तौति मम सहयोगी नरेन्द्र दत्त सेमवालः। ध्येयं वदन्ति शिवमेव हि केचिदन्ये शक्तिं गणेशमपरे तु दिवाकरं वै रूपे तु तैरपि विभासि यतस्त्वमेव तस्मात् त्वमेव शरणं मम दीनबन्धो। अहो दिव्यम्, धन्याः वयं हरिप्रणतिं श्रुत्वा। प्रियाः श्रोतृवृन्दाः, इदानीं श्रूयतां साप्ताहिकी वार्ता भागम्। अद्य साप्ताहिक्यः विविधाः राष्ट्रियाः अन्ताराष्ट्रियाः वार्ताः श्रावयति अस्मदीया सहयोगिनी डॉक्टर सुषमा शर्मा। प्रधानमन्त्रिणा असम राज्ये बहवः विकास परियोजनाः शुभारम्भिताः। प्रधानमन्त्रिणा नरेन्द्र मोदिना ब्रिटेन देशीय प्रधानमन्त्रिणा ऋषि सुनकेन दूरभाषमाध्यमेन वार्तालापं विहितम्। श्रीमोदिना भारतीय उच्चायोगस्य सुरक्षा प्रकरणम् उत्थापितम्। अशेष भारतदेशे बैसाखी बिहु, रोंगाली बिहु, नववर्ष, वैशाखादि मेसाडी, पुथंडु, पिरप्पु सदृशः पर्वणि हर्षोल्लासेन परिपालिताः। राष्ट्रेण डॉक्टर भीमराव अम्बेडकरस्य जयन्त्यावसरे तस्य स्मरणं विधाय भारत गौरव पर्यटन रेलयानं नवदिल्लीतः प्रारब्धम्। वाशिंग्टने G20 वित्तमन्त्रिणा सम्मेलने भारतदेशेनोक्तं यत् ऋतु वित्त विषये चर्चा सम्यक् दिशि अग्रे सरति। गृहमन्त्रिणा दिल्ल्यां जम्मू कश्मीरस्य सुरक्षा स्थितिः समीक्षिता। जयपुरे द्विदिवसीय महिला 20 उपवेशनात् प्राक् महिला पुरुष समानता विषये चर्चा विहितास्ति। अयि संस्कृतानुरागिणो ज्ञानार्जन ज्ञान प्रसार कर्म तत्परा ज्ञान वयो वृद्धाः सुधीयः श्रोतारः
सम्प्रति ज्ञान विज्ञान प्रभागे अस्माभिः सह संवादाय समुपस्थितः अस्ति श्री लाल बहादुर शास्त्री राष्ट्रिय संस्कृत विश्वविद्यालयस्य शोध संकाय प्रमुखः प्रोफेसर शिवशंकर मिश्र वर्यः। संवादं च अमुना समं साधयति अस्मदीयः सहयोगी सुरेश चंद्र शर्मा। नमो नमः। साप्ताहिक्याः प्रभागेऽस्मिन् सर्वेषां श्रोतृवर्याणां स्वागतम्। मित्राणि, अतीव हर्षस्य विषयः यत् विद्यावारिधि विद्यानिधिः सम्बद्धेभ्यः संस्कृत शोध संलग्नेभ्यः शोध निर्देशक विशिष्टाः दिल्लीस्थस्य श्री लाल बहादुर शास्त्री राष्ट्रिय संस्कृत विश्वविद्यालयस्य शोध संकाय प्रमुखाः प्रोफेसर शिवशंकर मिश्र वर्याः अद्य अस्माभिः सह संवादाय आकाशवाण्यां समुपस्थिताः सन्ति। मिश्र वर्याणां हर्षातिरेक अभिनन्दनवचोभिः आकाशवाणी पक्षतः अहं सुरेश चंद्र शर्मा हार्दिकम् अभिनन्दनं स्वागतं च करोमि। सर्वेभ्यः सादरं प्रणामाः। आकाशवाण्यां ये कार्यकर्तारः सन्ति तेषां समेषां कार्यकर्तॄणां हार्दिकम् अभिनन्दनम्। एषां साहाय्येन संस्कृतस्य समाचारः रेडियो माध्यमेन प्रसार्यते। कार्यक्रमेऽस्मिन् संलग्नानां डॉक्टर सुरेश शर्मवर्याणामपि अभिनन्दनं करोमि। महोदयाः, संवाद प्रभागस्य प्रथमे अंशे प्रश्नः यत् संस्कृत भाषा सम्बद्धाः ये शोध विषयाः भवन्ति तत् कथं शोध रूपेण चिह्नीक्रियन्ते अथ तत्र केन प्रकारेण शोध विषयाः अनुसन्धानाय चयनिताः भवन्ति इति विषये औत्सुक्य भावेन अस्माकं श्रोतारः ज्ञातुमिच्छामः। सुरेश शर्मा महोदयः, भवतः अयं प्रश्नः अत्यन्तं प्रासङ्गिकः। यदा शोधछात्राः सर्वप्रथमं शोधकार्याय प्रवृत्ताः भवन्ति स्नातकोत्तर परीक्षानन्तरं, तदा सर्वप्रथमं तेषां पुरतः इयमेव समस्या समायाति यत् कं विषयम् उद्दिश्य शोधकार्यं करणीयम्। यतः के विषयाः पूर्वं शोधछात्रिभिः शोधकार्याय चिताः, के अवशिष्टाः, एतस्य निर्धारणं तावत् क्लिष्टं कार्यम्। एतदर्थं तावत् छात्राः सर्वप्रथमं किं कुर्वन्ति, विश्वविद्यालयेषु प्रकाशित कृतशोधकार्याणां प्रकाशिता या सूची भवति तां सूचीं विलोक्यपि ते एतत् निर्धारयितुं पारयन्ति यत् के विषयाः पूर्वं शोधछात्रिभिः स्वीकृताः, के च अवशिष्टाः। एवमेव तावत् विषयचयन प्रसंगे शोधगंगा माध्यमेनापि ते विषयस्य निर्धारणं कर्तुं पारयन्ति। एवमेव तावत् विषयानुसारं के विषयाः इदानीम् अवशिष्टाः एतस्य निर्धारणार्थं ते तावत् पुस्तकालयेषु ग्रन्थालयेषु गत्वा तावत् विलोकयन्ति। विभिन्नेषु विश्वविद्यालयेषु शोधकार्याय प्रकाशिता या सूची अस्ति तां सूचीमपि ते विलोकयन्ति। एतदनन्तरं ते निर्धारणं कर्तुं पारयन्ति। वस्तुतः इदानीं तावत् विश्वविद्यालय अनुदान आयोगेन एषः नियमः निर्धारितः यत् प्लेगियरिजम् तावत् कॉपी यत् कार्यं क्रियते तत् कार्यं लोकाय समाजाय उपयोगीभूतं न भवति। अतः शोधछात्रैः एतत् निर्धारणम् अवश्यं करणीयं यत् तेषां यत् कार्यम् अस्ति तत् मौलिकं कार्यम् अस्ति, तत्र कॉपी नास्ति। एतत् निर्धारणम् अत्यन्तम् आवश्यकम् अस्ति। अतः शोधछात्राः तावत् विषयचयन प्रसंगे एतत् अवश्यम् अवधेयम्। एवमेव तावत् इदानीं तावत् आवश्यकता अस्ति शोधकार्यस्य अन्तःशास्त्रीय विषयाणाम्। ये खलु भौतिक विज्ञान, रसायन विज्ञान, जीव विज्ञान, प्राणि विज्ञान प्रभृतयः वैज्ञानिक विषयाः सन्ति। तेषु विषयेषु संस्कृत विषयस्य कथं तावत् सम्बन्धः भवेत्, अथ च संस्कृत विषये वैज्ञानिकी या सामग्री विद्यते तस्याः सामग्र्याः कथं प्रकाशनं भवेत्, एतत् तावत् इदानीं चिन्तनम् अपेक्षितं भवति शोधछात्राणां कृते। यतः शोधछात्राः यदि किमपि नूतनं मौलिकं विषयं स्वीकरिष्यन्ति तदा तेषां कार्यमपि अत्यन्तं विशिष्टं लोकोपयोगीभूतं भविष्यति। एतदेव तावत् विषयचयनस्य तावत् सामान्यतः नियमः इदानीं दृश्यते। मिश्र महोदयाः, सम्प्रति प्रश्नः यत् शोधछात्राः विभिन्नान् विषयान् चित्वा कथं भवद्भिः अग्रिमकार्यसमाचरणाय निर्दिष्टाः भवन्ति, केन प्रकारेण यथा समयं भवद्भिः शोधानुसन्धानकार्याय निर्देशाः प्रदीयन्ते ज्ञातुमिच्छामः।
भवताम् अयमपि प्रश्नः अत्यन्तं तावद् उपयोगीभूतः विद्यते, यतः शोधविषयस्य चयनानन्तरं तावद् शोधछात्रैः किं करणीयम्। सर्वप्रथमं किं करणीयम् अस्ति यद् शोधविषयिणी या सामग्री विद्यते, शोधकार्याय अपेक्षिता या सामग्री विद्यते, तस्याः सामग्र्याः संकलनं प्रथमं कार्यम्। यतः संस्कृतस्य वाङ्मयम् अत्यन्तं विपुलं विद्यते, अनेके ग्रन्थाः सन्ति, तेषु ग्रन्थेषु तस्य विषयस्य का सामग्री कस्मिन् ग्रन्थे विराजते, तस्याः सामग्र्याः सर्वप्रथमम् अन्वेषणं करणीयं भवति। अन्वेषणानन्तरं तावत् तस्याः सामग्र्याः अध्ययनं क्रियते, पठनं क्रियते, तदनन्तरम् एतस्य निर्धारणं कर्तुं शक्यते यद् अत्र या सामग्री विद्यते सा सामग्री शोधकार्याय अस्माकं कृते कथम् उपयोगीभूताः। अतः प्रथमं चरणं विषयचयनानन्तरं शोधसामग्र्याः संकलनम्। एतदनन्तरं तावत् यस्य विषयस्य ये विद्वांसः तत्र विद्यन्ते समस्तेषु राष्ट्रेषु, समस्ते तावत् देशे, तं समीपं गत्वा तावत् तस्य विषये यदि ज्ञानं क्रियते चेत् तदा तदपि शोधकार्याय उपयोगीभूतं भवति। शोधसामग्र्याः संकलनार्थं न केवलं तावत् पुस्तकालयेषु गत्वा ग्रन्थानाम् अवलोकनमेव करणीयम्, अपि तु इदानीं तावत् इंटरनेट् माध्यमेनापि, कोशमाध्यमेनापि, अस्य आचार्याणां ज्ञानमाध्यमेनापि तावत् विषयस्य व्यवस्थापनं, विषयस्य तावत् सम्यक् रूपेण तस्य आलोडनं कर्तुं शक्यते। अतः शोधछात्राः, अनुसन्धातारः विषयचयनानन्तरं तावत् शोधसामग्र्याः संकलनं कुर्वन्तु, अस्य तस्य बारम्बारम् अध्ययनं कुर्वन्तु। बारम्बाराध्ययनानन्तरेण किं भवति, तत्र यद् विशिष्टं तथ्यं भवति तत् स्वयमेव समक्षं समायाति। अतः सर्वप्रथमं शोधकार्याय किम् उपयोगीभूतम् अस्ति सामग्री तथ्यं, तस्य संकलनानन्तरं शोधकार्यं सम्पादनीयम्। यदि एवं क्रियते चेत् तर्हि भवतां शोधकार्यम् अत्यन्तं प्रामाणिकं, मौलिकं भविष्यति, लोकाय समाजाय उपयोगीभूतं भविष्यति इत्येव अहं चिन्तयामि। अस्तु आचार्यवर्याः, सम्प्रति आकाशवाण्याः श्रोतृवर्येभ्यः भवतां सन्देशः कः, अथ केन प्रकारेण शोधोपाधिभूषिताः अध्येतारः जीवने समाजे च आदर्शमयाः भवितुं शक्नुवन्ति इति विषये भवत्श्रीमुखेन आशीर्वचांसि। अन्तिमोऽयं प्रश्नः अत्यन्तं प्रासङ्गिकः, यतः अद्य ये छात्राः शोधकार्याय संस्कृत विशेषतः संस्कृत क्षेत्रे विद्यन्ते ते मूलग्रन्थान् न पठन्ति। यदि मूलग्रन्थस्य अध्ययनं न करिष्यन्ति चेत् तर्हि तेषां शोधकार्यं विशिष्टं, मौलिकम् अथ च समाजाय उपयोगीभूतं न भविष्यति। अतः मम तावत् अयमेव सन्देशः शोधछात्राणां कृते यत् मूलग्रन्थान् पठन्तु। ये अस्माकं पूर्वजाः, अस्माकं ऋषयः, अस्माकम् आचार्याः यान् ग्रन्थान् विरचितवन्तः, तान् ग्रन्थान् बारम्बारं तेषां यदि अध्ययनं क्रियते चेत् तर्हि तेषु ग्रन्थेषु निहितं यत् उपयोगीभूतं ज्ञानं, यत् अत्यन्तं तावत् अपरिहार्यम्, आवश्यकं यत् ज्ञानम् अस्ति तस्य ज्ञानस्य स्वयमेव प्रकाशनं भविष्यति। अतः समेषां शोधछात्राणां कृते मदीयः अयमेव सन्देशः यत् मूलग्रन्थान् अवश्यं पठन्तु। वेदस्य, वेदाङ्गस्य, सूत्राणाम् अथ च अन्ये विषयाः सन्ति, समस्तानां पुराणानां यदि बारम्बारं, समस्तानां काव्यानां, गद्यग्रन्थानां, भाष्यानां यदि बारम्बारम् अध्ययनं क्रियते तदा तत्र निहितं यद् विशिष्टं ज्ञानं तस्य ज्ञानस्य प्रकाशनं भविष्यति। तदपेक्षया यदि किमपि विशिष्टं करणीयम् अस्ति तदा पूर्वं यद् ज्ञानम् अस्माकं शास्त्रेषु निहितं तस्य ज्ञानस्य, तस्य तत्त्वस्य परिज्ञानं परमावश्यकम्। यदि पूर्वं यद् ज्ञानम् अस्ति तस्य ज्ञानस्य प्रकाशनम् अपि एकं कार्यं, परञ्च प्रकाशितस्य पूर्वज्ञानस्य तदपेक्षया यदि किमपि विशिष्टं, नवीनं, नूतनं ज्ञानं देयमस्ति। मान्यवर्याः, एतस्मै संवादाय भवद्भिः स्वीयः बहुमूल्यसमयः कल्पितः। आशीर्ज्ञानगङ्गा च श्रोतृवर्येभ्यः प्रवाहिता। तदर्थम् आकाशवाणी पक्षतः भवद्भ्यः पौनः पुन्येन हार्दाः धन्यवादाः, सादरं प्रणामाः। कार्यक्रमेऽस्मिन् उपस्थितेभ्यः सर्वेभ्यः श्रोतृजनेभ्यः हार्दिकं धन्यवादं विज्ञापयामि। नमो नमः, सादरं प्रणामाः। जयतु भारतम्, जयतु संस्कृतम्। बान्धवाः, श्रुतमस्माभिः प्रोफेसर शिवशंकर वर्यस्य असाधारणं व्याख्यानमिदं। रम्यः संवादोऽसौ ननु श्रुतिगोचरी कर्तव्यः।
अयि रसिकाः श्रोतारः, अत्रेदम् अवश्यमेवावधेयं यत् अस्मिन् कार्यक्रमे बालोचिताः सन्दर्भाश्चापि बालानां बोधाय, संस्कृतशिक्षणाय, प्रेरणाय च सन्ति समावेशिताः। सौन्दर्यातिशालिनीं वाग्वल्लरीम् आस्वादयितुम् अवश्यमेव कौतुकमनस्काः भवन्तः। अतः आयान्तु अनतिचिरमेव शृण्मः श्रोतृजनलतां भूतां शिवसूत्र कविताम्। बालाः जानन्ति वा वर्णमालाम्? अद्य अहं शिवसूत्ररूपेण वर्णमालां श्रावयामि। अ इ उन् रील् ऋक् ई ओङ् ऐ औच् हाय परत् लण् यामङ्गणन्नं ठ फै ठ ठ थश् जब गड दश् ख फ छ ठ थ ट ट त क पै शश सर हल्। अहो, कोकिलकण्ठेन श्रावितं ज्ञानप्रदं शिवसूत्रम् इदं श्रुत्वा मनो मे मोदते। प्रियाः सहृदयाः श्रोतारः, देशस्य ऐक्यभाव सम्पादने, श्रेष्ठता साधने च संस्कृतभाषा सर्वदा सर्वथा सर्वतो दृशा च समुपयुक्ता वर्तते। तर्हि आयान्तु अस्मदीया सहयोगिनी मुदिता बेतालः संस्कृत हिन्दी राजस्थानी भाषासु कतिचन वाक्यानि श्रावयति। प्रथमं वाक्यमस्ति, आयुर्वेदः प्राचीनतमा भारतीया चिकित्सा पद्धतिः विद्यते। पहला वाक्य है, आयुर्वेद प्राचीनतम भारतीय चिकित्सा पद्धति है। राजस्थानी में आयुर्वेद भारतरी पुरानी चिकित्सा पद्धति है। द्वितीयं वाक्यमस्ति, आचार्यौ चरक सुश्रुतौ प्रसिद्धौ आयुर्वेद वैद्यौ आस्ताम। दूसरा वाक्य है, आचार्य चरक और सुश्रुत आयुर्वेद के प्रसिद्ध वैद्य थे। राजस्थानी में इनरा प्रसिद्ध वैद्य आचार्य चरक और सुश्रुतः। तृतीयं वाक्यमस्ति, आचार्यः सुश्रुतः शल्य चिकित्सायाः प्रवर्तको विद्यते। तीसरा वाक्य है, आचार्य सुश्रुत शल्य चिकित्सा के जनक कहलाते हैं। राजस्थानी में आचार्य सुश्रुत शल्य चिकित्सारा जनकः। चतुर्थं वाक्यमस्ति, आचार्यः चरकः औषधानां विशेषज्ञः आसीत्। चौथा वाक्य है, आचार्य चरक औषधियों के ज्ञाता थे। राजस्थानी में आचार्य चरक औषधियोरा ज्ञाताः। पंचमं वाक्यमस्ति, एतयोः आचार्ययोः चिकित्सा पद्धतयः अधुनापि प्रासंगिक्यः सन्ति। पांचवा वाक्य है, दोनों आचार्यों की चिकित्सा पद्धति आज भी प्रासंगिक है। राजस्थानी में दोई आचार्योरी चिकित्सा पद्धति आज तोई प्रासंगिक है। धन्यवादाः। अयि भोः संस्कृतेच्छुकाः, सम्प्रति आन्वीक्षिकी प्रभागे अहं प्रतिपादयिष्यामि यत् एप्रिल मासस्य 14 दिनाङ्के वैशाखी पर्वः अशेषे हि देशे आमान्यते। एप्रिल मासस्य 14 दिनाङ्के डॉक्टर भीमराव अम्बेडकरस्य जयन्त्यवसरः अपि आमान्यते। असौ भारतीय संविधानस्य जनकः, समाज परिष्करश्चापि अवर्तत। अयि भोः सुमान्याः श्रोतारः, यथा वयं सर्वे जानीमः, प्रतिसप्ताहम् अस्माभिः एकस्य पुस्तकस्य समीक्षा क्रियते। अस्मिन्नेव उपक्रमे अद्य एकता की बोलती तस्वीरें इत्यस्य संस्कृतानुवादेन संवलितस्य प्रतिरूपम् एकतायाः सवाक चित्राणि पुस्तकमिदं समीक्ष्यते। देशे विविध जातीनां, धर्माणां, सम्प्रदायानां, संस्कृतीनां, भाषाणां च जनाः निवसन्ति। देशस्य अखण्डतायै, विकासाय च जनेषु एकता परमावश्यकी। अस्मिन् पुस्तके एतादृशं साहित्यं प्राणान् सम्पादयति। लेखकः एतादृशाः कथाः, कथात्मक चित्राणि च प्रस्तुतवान्, याः एकतायै, बन्धुतायै च प्रेरणाः ददाति। सहैव जनेषु स्नेहस्य गङ्गामपि प्रवाहयति। भारत प्रशासनस्य सूचना प्रसारण मन्त्रालयेन प्रकाशिते अस्मिन् पुस्तके दत्तावधानिनः समे अपि विद्वांसः अभिनन्दनीयाः। विशिष्य ग्रन्थस्यास्य अनुवादिका स्वाति शाकम्भरी इत्येषा अपि एतदर्थं वन्दनीया। आशास्महे यदिदं पुस्तकं सम्यगधीत्य पाठकाः निश्चप्रचं लाभान्विताः भविष्यन्ति इति।
अयि मे प्रिय बान्धवाः, साम्प्रतं कार्यक्रमोऽयं निवर्तनवेलायाम् उपगतो विद्यते। अतः कार्यक्रमस्यास्य समापनार्थम् अहं भवतां रसिकानाम् अनुज्ञां प्रार्थयामि। सत्रस्यास्य विषये कृपया भवतां प्रतिस्पन्दान् sanskritsaप्ताहिकी@gmail.com इति ईमेल माध्यमेन प्रेषयन्तु इति प्रार्थये। आगामि सप्ताहे अभिनवं रञ्जकम् अङ्कमादाय यथासमयं पुनर्मिलामः। धन्यवादाः।